श्रीमद् वाल्मीकि रामायणम् अयोध्या कांडम् नवनवतितमः सर्गः मातृरानेतुं वसिष्ठं संदिशन् प्रचलन् भरतस्तत्तद् आश्रमलिंगानि शत्रुघ्नाय दर्शयन् वर्णशाला माससाद रामादीन् दृष्ट्वा तेषां पादाभिवादने प्रयतमानोऽपि भरतस्तापसवेश दर्शनेन बाष्पाकुलनयनो अबन्धुरेऽपि स्खलन् पपात अभिवादयमानौ भरतशत्रुघ्नौ रामः समालिलिङ्ग सुमन्त्रा गुह रामलक्ष्मणाः समाजग्मुः निविष्टायां तु सेनायाम् उत्सुको भरतस्ततः जगाम भ्रातरं द्रष्टुं शत्रुघ्नमनुदर्शयन् ऋषिं वसिष्ठं सन्दिश्य मातृर्मे शीघ्रमानय इति त्वरितमग्रे स जगाम गुरुवत्सलः सुमन्त्रस्त्वपि शत्रुघ्नं दूरात् अदूराधन्वपद्यत रामदर्शनजस्तर्षो भरतस्येव तस्य च गच्छन्नेवात भरतस्तापसालय संस्थितां भ्रातुः पर्णकुटीं श्रीमान् उटजं च ददर्शः शालायां स्वग्रतस्तस्य ददर्श भरतस्तदा काष्ठानि चावभग्नानि पुष्पाण्यपचतानि च स लक्ष्मणस्य रामस्य ददर्शाश्रमे आश्रममेयुषः कृतं वृष्वेव विज्ञानं कुशचीरैः क्वचित् ददर्श भवने तस्मिन् महतः सञ्चयान् कृतान् मृगाणां महिषाणां च करीषैः शीतकारणान् गच्छन्नेव महाबाहुर्द्युतिमान् भरतस्तदा शत्रुघ्नं चाब्रवीद्धृष्टस्तानमात्यांश सर्वशः मन्ये प्राप्ता स्म तं देशं भरद्वाजोऽयमब्रवीत् नाति दूरे हि मन्येऽहं नदीं मन्दाकिनीमितः उच्चैर्बद्धानि क्षीराणि लक्ष्मणेन भवेदयम् अभिज्ञानकृतः पन्ता विकाले गन्तुमिच्छता इतश्चोदात्तदन्तानं कुञ्जराणां तरस्विनां शैलपार्श्वे परिक्रान्तम् अन्योन्यमभिवद्गर्जताम् यमेवाध्यातुमिच्छन्ति तापसा सततं वने तस्यासौ दृश्यते धूमः सङ्कुलः कृष्णवर्त्मनः अत्राहं पुरुषव्याघ्रम् गुरुसत्कारकारिणम् आर्यं द्रक्ष्यामि संहृष्टं महर्षिमिव राघवम् अथ गत्वा मुहूर्तं तु चित्रकूटं स राघवः मन्दाकिनीमनुप्राप्तस्तं जनं छेद अब्रवीत् जगत्यां पुरुषव्याघ्र आस्ते वीरासने रतः जनेन्द्रो निर्जनं प्राप्य जिङ्के जन्म सजीवितं मत्कृते व्यसनं प्राप्तो लोकनाथो महाद्युतिः सर्वान् कामान् परित्यज्य वने वसति राघवः इति लोक समाकृष्टः पादेष्वद्य प्रसादयन् रामं तस्य पतिष्यामि सीताया लक्ष्मणस्य च एवं सविलपंस्तस्मिन् वने दशरथात्मजः ददर्श महतीं पुण्यां पर्णशालां मनोरमां सालतालाश्वकर्णानां पर्णैर्बहुभिरावृतां विशालां मृदुविस्तीर्णां कुशैर्वेदिमिवाध्वरे शक्रायुधानि काशैश्च
कार्मुकैर् भारसाधनैः रुक्मपृष्टैर्महासारैः शोभितां शत्रुबाधकैः अर्करश्मिप्रतीकाशैर्घोरैस्तूनगतैशरैः शोभितां दीप्तवदनैः सर्पैर्भोगवतीमिव महारजतवासोभ्याम् अस्सीभ्यां च विराजितां रुक्माबिन्दुविचित्राभ्यां चर्मभ्यां चापि शोभिताम् गोगाङ्गुलीत्रैरासक्तैः चित्रकाञ्चनभूषितैः अरिसङ्घैरणा दृश्यां मृगैः सिंहगुहामिव प्रागुदप्रव्रणां वेदीं विशालां दीप्तपावकां ददर्श भरतस्तत्र पुण्यां रामनिवेशने निरीक्ष सुमुहूर्तं तु ददर्श भरतो गुरुम् उटजे राममासीनं जटामण्डलधारिणं कृष्णाजिनदरं तं तु क्षीरवल्कलवाससं ददर्श राममासीनम् अभितः पावकोपमम् सिंहस्कन्दं महाबाहुं पुण्डरीकनिबेक्षणं पृथिव्यासागरान्ताया भर्तारं धर्मचारिणम् उपविष्टं महाबाहुं ब्रह्माणमिव शाश्वतं स्थण्डिले दर्भसंस्तीर्णे सीतया लक्ष्मणेन च तं दृष्ट्वा भरतः श्रीमान् दुःखमोहपरिप्लुतः अभ्यदावत धर्मात्मा भरतः केकयी सुतः दृष्ट्वैव विललापार्तो बाष्पसन्दिग्धया गिरा अशक्नुवन् वारयितुं धैर्याद्वचनमब्रुवन् यः संसदि प्रकृतिभिर्भवेत्युक्त उपासितुं वन्यैर्मृगैरुपासीन सोऽयमास्ते ममाग्रजः वासोभिर्बहुसहस्रैर्यो महात्मा पुरोचितः मृगाजिने सोऽयमिह प्रवस्ते धर्ममाचरन् आधारयद्यो विविधाश्चित्रा सुमनसः सदा सोऽयं जटाभारमिमम् सहते राघवः कथं यस्य यज्ञैर्यथादिष्टैर्युक्तो धर्मस्य सञ्चयः शरीरक्लेशसम्भूतं सधर्मं परिमार्गते चन्दनेन महार्हेण यस्माङ्गुमुपसेवितं मलेन तस्याङ्गमिदं कथमार्यस्य सेव्यते मन्निमित्तमिदं दुःखं प्राप्तो रामः सुखोचितः दिग्जीवितं नृशंसस्य मम लोकविगर्हितम् इत्येवं विलपन्ति दीनः प्रस्विन् न सुखपङ्कजः पादावप्राप्य रामस्य पपात भरतो रुदन् दुःखाभितप्तो भरतो राजपुत्रो महाबलः उक्त्वार्येति सकृदीनं पुनर्नोवाच किञ्चन बाष्पैः पिहितकण्ठश्च प्रेक्ष्य रामं यशस्विनम् आर्येत्येवाभिसङ्कृष्य व्याहर्तुं नाशकत्ततः शत्रुघ्नश्चापि रामस्य ववन्दे चरणौ रुदन् तावुभौ च समालिङ्ग्य रामो अप्यश्रून्यवर्तयत् तावुभौ च समालिङ्ग्य रामोऽप्यश्रून्यवर्तयत् ततः सुमन्त्रेण गुहेण चैव समीयतु राजसुतावरण्ये दिवाकरश्चैव निशाकरश्च यताम्बरे शुक्रबृहस्पतिभ्याम् तान् पार्थिवान् वारणयूतपार्हान् समागतांस्तत्र महत्
ಚರಣ್ಯೆ ವನೌಕಸಸ್ತೆ ಭೀಸಮೀಕ್ಷ್ಯ ಸರ್ವೇ ತ್ವಶೂನ್ಯಮುಚ್ಛನ್ ಯಮುಂಚನ್ ಪ್ರವಿಹಾಯ ದಹರ್ಷಂ. ಇತ್ಯಾಶೇ ಶ್ರೀಮದ್ ರಾಮಾಯಣೆ ವಾಲ್ಮೀಕಿಯೇ ಆದಿಕಾವ್ಯೇ ಅಯೋಧ್ಯಾಕಾಂಡೇ ನವನವತಿತಮಃ ಸರ್ಗಃ.